इति। इदानीं जन्माद्यधिकरणम् आरभ्यते। जन्माद्यधिकरणे जन्माद्यस्य यतः इति सूत्रम्। अत्रापि पूर्वपक्षः विस्तरेण पूर्वपक्षः न प्रदर्शितः भाष्यकारैः। साक्षादेव सूत्रम् अवतारितं। ब्रह्म जिज्ञासितव्यम् इत्युक्तं किं लक्षणं पुनस्तद्ब्रह्म इत्यत आह। भगवान् सूत्रकारः जन्माद्यस्य यतः इति। पूर्वपक्षः सूचितः। वस्तुगत्या पूर्वपक्षम् उक्त्वा सिद्धान्तं वक्तुं सूत्रम् अवतारणीयं। कुत्रचित् अधिकरणे साक्षात् पूर्वपक्षसूत्रमेव भवति। पूर्वपक्षसूत्रम् इति भवति। तत्र तत् सूत्रमादाय पूर्वपक्षः क्रियते, प्रदर्श्यते। कुत्रचित् अधिकरणे पूर्वपक्षसूत्रं विशिष्य न भवति। तत्रापि भाष्यकारैः उत्सूत्रं पूर्वपक्षः विरच्यते। उत्सूत्रम् इति व्यवहारः। उत्सूत्रं सूत्रात् बहिः सूत्रं नास्ति, पूर्वपक्षसूत्रं नास्ति चेदपि अस्मिन् अधिकरणे अयं पूर्वपक्षः एवं प्राप्ते उच्यते इति सिद्धान्तसूत्रत्वेन सूत्रस्य अवतरणं कुर्वन्ति। उत्सूत्रं पूर्वपक्षः इति व्यवहारः। अत्रापि अस्मिन् अधिकरणे पूर्वपक्षसूत्रं नास्ति, तर्हि उत्सूत्रं पूर्वपक्षप्रदर्शनीय खलु। तत् प्रदर्श्यते वा इत्युक्ते सूच्यते। ब्रह्म जिज्ञासितव्यम् इत्युक्तम् एवं किल। ब्रह्म विचारणीयं, ब्रह्मविचारप्रतिज्ञा कृता। ब्रह्मविचारणीयम् इति प्रतिज्ञा कृता। किं लक्षणं पुनस्तद्ब्रह्म इत्यत आह भगवान् सूत्रकारः। किं लक्षणं पुनस्तद्ब्रह्म। किं लक्षणम् इत्युक्ते किं लक्षणम् इति न, किं लक्षणं यस्य तत्। किं लक्षणं ब्रह्मणः इति उक्तं। किं लक्षणं ब्रह्म, ब्रह्म किं लक्षणम्। अत्र किं शब्दः आक्षेपार्थे। लक्षणं न घटते इत्यर्थः। तस्मात् पूर्वपक्षः सूच्यते इति। लक्षणं न घटते। एवञ्च यदि लक्षणं न घटते तर्हि लक्षणाभावात् न विचारणीयम् इति प्राप्तं। विचारस्तु कदा कर्तुं शक्यते, लक्षणप्रमाणादिसम्भवे एव, नो चेत् न सम्भवति। अत्र तु लक्षणं न सम्भवति इति कृत्वा विचारः प्रतिज्ञातोपि विचारः कर्तुं न शक्यते। इत्येवं पूर्वपक्षे प्राप्ते अस्ति लक्षणम् इति वक्तुं जन्माद्यस्य यतः इति सूत्रम् आरभ्यते इति रीतिः। तत्र कुतः लक्षणं न सम्भवति इत्युक्ते जन्मादिकारणत्वं ब्रह्मणि, शुद्धे ब्रह्मणि न भवति इति मन्वानस्य प्रश्नः निर्धर्मकत्वात्। आरोपितमेव लक्षणं भवतु इति उच्यते चेत् आरोपितस्य धर्मस्य लक्षणत्वोक्तौ महान् अतिप्रसङ्गो भवति। यत्र कुत्रापि यत्किञ्चित् आरोप्यते तत्सर्वं लक्षणं भवेत्। एवञ्च वायोरपि गन्धवत्वं लक्षणं भवेत्। आरोपितगन्धस्तु वायौ वर्तते इत्युक्ते सिद्धान्तः वक्तव्यः। जन्माद्यस्य यतः इत्येव लक्षणं, जन्मादिकारणत्वमेव लक्षणं, आरोपितस्यापि धर्मस्य लक्षणत्वं भवति। कदा भवति? असाधारणधर्मश्चेत् भवति। आरोपितम् इत्येतावता लक्षणं न भवति इति न, आरोपितमपि लक्षणं भवति। कदा भवति? असाधारणधर्मश्चेत्। असाधारणधर्मो लक्षणम् इत्येव लक्षणस्य लक्षणम्। आरोपित अनारोपितसाधारणमेतत् इति स्वीकर्तव्यम् इत्यभिप्रायः। तथा हि तत्र किम् अपेक्षते? असाधारणधर्मः इति असाधारणधर्मत्वं साधयितुं किम् अपेक्षते इत्युक्ते आरोप्यमाणोऽपि सः धर्मः तत्रैव आरोप्यते इत्यत्र प्रमाणम् अपेक्षते। तत्रैव आरोप्यते सः। जगत्कारणत्वं ब्रह्मणि आरोपितं नाम अन्यत्र विद्यमानं जगत्कारणत्वम् अत्र आरोप्यते इति न, तत्रैव तत् व्यावहारिकसम्बन्धेन
व्यावहारिकतादात्म्येन जगत्कारणत्वं ब्रह्मण्येव अस्ति, न तु अन्यत्र। अन्यत्र विद्यमानस्य अन्यत्र आरोपः इति न, ब्रह्मण्येव तत्, ब्रह्मण्येव तत् ब्रह्मण्यपि पारमार्थिकसम्बन्धेन नास्ति। तदेव मायायां विद्यमानं जगत्कारणत्वं ब्रह्मण्य आरोपितमिति न, तथा न। ब्रह्मणि जगत्कारणत्वं कथमुच्यते? ब्रह्मणः विवर्तोपादानत्वम् आदाय उच्यते किल। ब्रह्मणः अधिष्ठानत्वमेव कारणत्वं, विवर्तोपादानम् इति अत एव अनेन अभिप्रायेण उच्यते। जगदाकारेण परिणममानम् आयाधिष्ठानत्वं वा जगत् परिभाषायाम् उक्तम्। अस्तु, ब्रह्मणि जगत्कारणत्वं नाम अधिष्ठानत्वमेव। साक्षात् मायावच्छिन्ने ब्रह्मणि अध्यस्यते इति वा? अस्तु, मायाधिष्ठानत्वमिति अन्यल्लक्षणं। मायावच्छेदेन ब्रह्मणि जगत्कारणत्वमस्ति, माया अनवच्छेदेन नास्ति इत्यभिप्रायः। शुद्धे ब्रह्मणि जगत्कारणत्वं नास्ति इति उच्यते खलु ग्रन्थेषु। कः अभिप्रायः? माया अनवच्छिन्ने ब्रह्मणि नास्ति, माया अवच्छिन्ने वर्तते। तर्हि मायावच्छिन्नेपि ब्रह्मणि पारमार्थिकसम्बन्धेन वर्तते वा? तावदेव। इति नियमः नास्ति इति, सोपाधिकभ्रमो नायं, सोपाधिकभ्रमः अयं न। सोपाधिकभ्रमस्थले उपाधौ विद्यमानम् अत्र आरोप्यते इति वक्तव्यम्। इदानीं पश्यन्तु, अत्र विवर्तोपादानत्वं खलु वक्तव्यम्। इदम् अन्यत्र विद्यमानं ब्रह्मणि आनीतं वा? परिणाम्योपादानत्वं मायायाम् अस्ति, तद् ब्रह्मणि न आनीयते। मायायां विद्यमानं परिणाम्योपादानत्वं ब्रह्मणि न आनीयते। आनीयते, तेन किं? तथा मायायां यादृशं जगत्कारणत्वं तादृशं जगत्कारणत्वं ब्रह्मणि आनीयते वा? तावता किं? मायायां विद्यमानमेव जगत्कारणत्वम् अत्र आनीतमिति वक्तव्यं चेत् परिणाम्योपादानत्वम् आनीतम् इति स्यात्। तथा विवक्षा नास्ति। अतः यादृशं जगत्कारणत्वं ब्रह्मणि उच्यते, यादृशं जगत्कारणत्वं ब्रह्मणो लक्षणं, तद् ब्रह्मण एव नान्यस्य इति कृत्वा असाधारणधर्मोऽयं भवितुमर्हति। गन्धवत्वं वायोर्लक्षणं स्यात् इति भवता आक्षिप्तं, तदयुक्तं। कुतः? गन्धवत्वं जलेपि आरोप्यते, आरोपितसम्बन्धेन जलेपि अस्ति, अन्यत्रापि अस्ति इति कृत्वा तत् गन्धवत्वं काल्पनिकसम्बन्धेनापि वायौ एव आरोप्यते इति नास्ति। अथवा केनापि स्वाश्रयसंयुक्तत्वसम्बन्धेनापि वायौ एव आरोप्यते इति नास्ति, यत्र कुत्रापि आरोपयितुं शक्यते। तस्मात् तद् वायोर्लक्षणं न भवति, असाधारणधर्मत्वाभावादेव। एवञ्च कुत्र? इदानीं भवता प्रष्टव्यं। सम्यक् सम्यक् सम्यक्, तस्यापि उत्तरं मया उक्तं, परन्तु पुनः वदामि। कश्चित् पृच्छेत्, साङ्ख्यः पृच्छेत् अचेतनप्रधानस्यैव जगत्कारणत्वमस्तु, नैयायिकः पृच्छेत् परमाणूनामेव जगत्कारणत्वमस्तु, बौद्धः अन्यत् किञ्चित् पृच्छेत्। एवं रीत्या तेषां सर्वेषां भ्रमः इति इदानीं वक्तव्यम्। अस्माकं पक्षतः यदा उच्यते तदानीं तेषां सर्वेषां भ्रमः। तर्हि तत्र सर्वत्रापि आरोप्यते, आरोपितसम्बन्धेन तत्रापि अस्ति, अचेतनप्रधानेपि अस्ति इति वक्तुं शक्यते। तर्हि ब्रह्मण्येव आरोप्यते इति कथं? भ्रमश्चेत् अन्यत्रापि आरोपयितुं शक्यते किल इति। अस्य समाधानं मया किम् उक्तं? व्यावहारिकसम्बन्धेन ब्रह्मण्येव आरोप्यते, अन्यत्र प्रातिभासिकं तद्। कुतः? परमाणुर्न जगत्कारणम् इति तु अन्येन न्यायेनैव तत्र स्वातन्त्र्येण निराकरणं कर्तुं शक्यते, ज्ञानेन निवर्त्यं भवति तत्, अविद्यातिरिक्तदोषजन्यं भवति तत् सः आरोपः। अत्र तु अविद्यामात्रेण ब्रह्मणि आरोपः, जगत्कारणत्वस्य
ब्रह्मणि आरोपे कर्तव्ये दोषविधया अविद्यैव कारणम् अन्यत् किञ्चित् कारणमस्ति वा नास्ति परमाणुः जगत्कारणमिति कश्चित् भ्रान्तश्चेत् तस्य कारणान्तरमपि अस्ति भ्रान्तेः इति कृत्वा प्रातिभासिकसम्बन्धेन सह आरोपः परमाणौ जगत्कारणत्वस्य आरोपः सम्भवति परन्तु प्रातिभासिकसम्बन्धेन न तु व्यावहारिकसम्बन्धेन अतः व्यावहारिकसम्बन्धेन एवञ्च व्यावहारिकं जगत्कारणत्वमिति व्यावहारिकं जगत्कारणत्वमित्येव न व्यावहारिकः सम्बन्धः इत्येव वक्तव्यं जगत्कारणत्वं व्यावहारिकं सर्वस्यापि तस्य व्यावहारिकसम्बन्धेन आरोपः इत्येव वक्तव्यं तद्ब्रह्मण्येव एवञ्च व्यावहारिकं जगत्कारणं ब्रह्मैव इति वक्तव्यं व्यावहारिकं जगत्कारणं ब्रह्मैव खलु पारमार्थिकं जगत्कारणमिति किमपि नास्ति व्यावहारिकं जगत्कारणं नाम ब्रह्मैव परमाणुः जगत्कारणम् इत्युक्ते प्रातिभासिकं जगत्कारणं केषाञ्चित् तत्र भ्रमो वर्तते इति एवं रीत्या सः व्यावहारिकः तादात्म्यसम्बन्धः एतैः तत्र जगत्कारणत्वम् इत्युक्ते नैयायिकरीत्या स्वरूपसम्बन्धः इति वक्तव्यम् अस्माकं तु नैयायिकाभिमतस्वरूपसम्बन्धस्थाने नैयायिकाभिमतसमवायसम्बन्धस्थाने नैयायिकाभिमत अभेदसम्बन्धस्थाने च एक एव सम्बन्धः तादात्म्यम् अतः मया तादात्म्यमित्युक्तम् इदञ्च तादात्म्यं व्यावहारिकमपि भवति प्रातिभासिकमपि भवति शुक्तौ रजतस्य तादात्म्यं प्रातिभासिकं मृदि घटस्य तादात्म्यं व्यावहारिकम् एवं रीत्या जातं वा तथा च लक्षणं सम्भवति जगत्कारणत्वमेव लक्षणम् इदं सम्भवति अतः निरूपणं विचारप्रतिज्ञा युज्यते एतावत्पर्यन्तम् अस्माभिः स्वातन्त्र्येण वक्तव्यं भाष्यकारैस्तु सूत्रार्थम् उक्त्वा अग्रे गतमस्ति सङ्गतिरपि पूर्वाधिकरणात् अस्मिन् अधिकरणे सङ्गतिः आक्षेपिकी सङ्गतिः इति वक्तुं शक्यते आक्षेपिकी सङ्गतिः तदपि वक्तुं शक्यते तत्र क्षणं मया सत्यं तत्र तटस्थलक्षणाक्षेपः मया उक्तः जन्मादिकारणत्वं तटस्थलक्षणं तटस्थलक्षणाक्षेपः परिहारश्च मया उक्तः एवमेव स्वरूपलक्षणाक्षेपः परिहारश्च वक्तव्यः अस्मिन् लक्षणे जन्माद्यस्य यतः इत्यत्र यच्छब्दोपादानात् स्वरूपलक्षणमपि सूच्यते इत्यस्ति जन्माद्यस्य यतः इत्यत्र सर्वनामघटिततया किमर्थं निर्देशः क्रियते इत्यस्य समाधानं वक्तव्यम् अथातो ब्रह्मजिज्ञासा जन्मादिकारणम् इति सूत्रयितुं शक्यमासीत् खलु जन्मादिकारणं ब्रह्म इति सूत्रे कर्तव्ये जन्मादि अस्य यतः एवं रूपेण सूत्रविन्यासस्य किञ्चित् प्रयोजनं वक्तव्यं तदनन्तरं वक्ष्यामि अत्र अन्ते आगच्छति तत्र स्वरूपलक्षणसूचनाय इति समाधानं कथं तत् एवं जन्माद्यस्य यतः इति कथनेन स्वरूपलक्षणसूचनं कथं भवति इति निरूपणीयम् अन्ते वदिष्यामि एवञ्च स्वरूपलक्षणमपि अत्र उच्यते सूत्रे केवलं तटस्थलक्षणं न स्वरूपलक्षणं नाम सत्यं ज्ञानम् अनन्तम् इदं स्वरूपलक्षणं तदपि अत्र सूच्यते इत्युक्ते पूर्वपक्षिणा किं वक्तव्यं तदपि न सम्भवति स्वरूपलक्षणमपि न सम्भवति इति पूर्वपक्षः कर्तव्यः तत्र उक्तं नित्यत्व सत्यत्व ब्रह्मधर्माः ये ब्रह्मधर्मत्वेन प्रसिद्धाः निर्धर्मकस्यापि ब्रह्मणः व्यावहारिकधर्माः भवन्ति किल निर्धर्मकत्वं नाम पारमार्थिकधर्मशून्यत्वं व्यावहारिकधर्माः इति रूपेण वक्तुं शक्याः केचित् धर्माः भवन्ति सत्यत्वं ज्ञानत्वम् अनन्तत्वं नित्यत्वं शुद्धत्वं बुद्धत्वम् एवम् उच्यते किल एतत् सर्वम् अन्यत्र अप्रसिद्धम् अत एव स्वरूपलक्षणम् अन्यत्र अप्रसिद्धं प्रसिद्धं हि लक्षणं भवति न तु अप्रसिद्धम् इति कृत्वा पूर्वपक्षः एतेषां धर्माणां
मानान्तरेण प्रसिद्ध्यभावात् प्रसिद्धं हि लक्षणं भवति श्रुत्यापि बोधयितुम् अशक्यत्वात् इत्येवं कथञ्चित् पूर्वपक्षः कर्तव्यः। सिद्धान्तिना किं वक्तव्यं? श्रुत्या तु बोधयितुं शक्यते। प्रष्टुः आशयः अयमेव भवति, निर्धर्मकत्वादेव सोऽपि धर्मो न भवति, अन्यत्र प्रसिद्धोपि न भवति, धर्मोपि न भवति। धर्मश्चेत् निर्धर्मकत्वभङ्गः इति पूर्वपक्षं नीत्वा सिद्धान्ते वक्तव्यं तत्र किं ब्रह्मणो निर्धर्मकत्वं नाम पारमार्थिकधर्मशून्यत्वं, व्यावहारिकाणाम् एतेषां सत्त्वे विरोधो नास्ति। अपि च इदमपि पूर्वपक्षी कर्तुं शक्यते, धर्मश्चेत् कथं स्वरूपलक्षणम् इत्युच्यते? स्वरूपं हि स्वरूपलक्षणम् इत्युक्ते स्वरूपमपि धर्मत्वेन परिकल्प्य स्वरूपलक्षणम् उच्यते, वक्तुं शक्यते। एवं रीत्या पूर्वपक्षसिद्धान्तयोः घटनं कर्तव्यं। कश्चित् अंशः पूर्वपक्षे स्थापनीयः, तस्य समाधानं सिद्धान्ते वक्तव्यम्। एवं तटस्थलक्षणाक्षेपः स्वरूपलक्षणाक्षेपश्च किं शब्देन सूचितः, किं लक्षणं पुनस्तद्ब्रह्म इत्यत्र एतावद्दूरं व्याख्यानं। किम् आक्षेपे इति तत्र जातं वा? मया किमपि अन्यद् वक्तुम् आरब्धम्। आक्षेपिकी सङ्गतिः। अत्र सङ्गतिविचारे किञ्चित् वदामि। आनन्तर्यसङ्गतिः आक्षेपिकी सङ्गतिः इति उच्यते। अत्र पूर्वाधिकरणसिद्धान्तस्य उत्तराधिकरणपूर्वपक्षस्य सम्बन्धः सङ्गतिशब्देन उच्यते। आक्षेपिकी सङ्गतिः इत्युक्ते पूर्वाधिकरणसिद्धान्तम् आक्षिप्य इदम् अधिकरणं प्रवर्तते इति। कथम्? उक्तमेव मया, पूर्वाधिकरणे विचारः कर्तव्यः इति प्रतिज्ञा कृता। इदानीं किं क्रियते? विचारः न कर्तव्यः। कुतः? लक्षणाभावात्। विचार्यस्य ब्रह्मणः लक्षणमेव नास्ति, लक्षणस्य परीक्षा खलु विचारः। एवं एवं न आरम्भणीयं। परीक्षाग्रन्थः खलु विचारः इति न उच्यते। विचारः कर्तव्यः इत्युक्ते लक्षणं वक्तव्यं, तदेव न सम्भवति चेत् विचारो न भवति इति कृत्वा आक्षेपः क्रियते। अतः आक्षेपिकी सङ्गतिः। किञ्चित् सङ्गतिविषये वदामि। अधिकरणस्य पञ्चाङ्गानि इत्युक्तं खलु। सङ्गतिश्चेति पञ्चाङ्गं, सङ्गतिः प्रयोजनं च इत्यपि अस्ति। तद् युज्यते, यतः प्रयोजनमपि सर्वत्र वक्तव्यं। पूर्वपक्षे प्रयोजनं, सिद्धान्ते प्रयोजनं। षडङ्गानि भवन्तु। श्लोकोपि तदनुसारेण परिवर्तितः अस्ति। विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरः प्रयोजनं सङ्गतिश्च। प्रयोजनं सङ्गतिश्च किं पूर्वं कथमासीत्? सङ्गतिश्चेति पञ्चाङ्गं शास्त्रेऽधिकरणं विदुः, प्रयोजनं सङ्गतिश्च शास्त्रेऽधिकरणं विदुः। तावदेव। प्रयोजनं सङ्गतिश्च शास्त्रेऽधिकरणं विदुः, तथा कर्तव्यं। तथा क्रियते, कृतमस्ति। प्रयोजनमपि निरूप्यते। प्रयोजनं नाम पूर्वपक्षस्य खण्डनाभावे यत् सिद्ध्यति तदेव प्रयोजनम्। इदानीम् अत्र पूर्वपक्षः कः आसीत्? लक्षणं नास्ति इति। इदं लक्षणं नास्ति इत्ययं पूर्वपक्षः यदि न खण्ड्यते तर्हि का स्थितिर्भवति? तथा न। पूर्वपक्षे प्रयोजनं किम्? पूर्वपक्षे प्रयोजनम् इत्युक्ते प्रयोजनं नाम अभीष्टम् इत्यर्थो न। अत एव मया उक्तं पूर्वपक्षे प्रयोजनं नाम अभीष्टं न, अनभीष्टमेव। परन्तु पूर्वपक्षस्य स्थितौ किं भविष्यति? शास्त्रं न विचारणीयम् इति भविष्यति किल? तदेव पूर्वपक्षः यदि न निराक्रियते तर्हि शास्त्रं न विचारणीयम् इति परिवस्यति। इदमेव पूर्वपक्षे फलं। यदि लक्षणमस्ति तर्हि शास्त्रं विचारणीयम् इति भविष्यति।
सङ्गतिः अत्र शास्त्रसङ्गतिः, अध्यायसङ्गतिः, पादसङ्गतिः, आनन्तर्यसङ्गतिः इति चतुर्विधा सङ्गतयः निरूप्यन्ते। शास्त्रसङ्गतिः प्रथमतः सङ्गतीनां द्वेधा विभागः, अन्तर्भावसङ्गतिः आनन्तर्यसङ्गतिश्चेति। अन्तर्भावसङ्गतिः आनन्तर्यसङ्गतिश्चेति। अन्तर्भावसङ्गतिः त्रेधा, शास्त्रान्तर्भावः, अध्यायान्तर्भावः, पादान्तर्भावश्च। एतत् सर्वं किमुच्यते इत्युक्ते अस्माभिः अनुबन्धचतुष्टयं वदामः खलु, तत्र सम्बन्धः इत्यस्ति, प्रतिपाद्यप्रतिपादकभावसम्बन्धः इति कश्चन वर्तते। तर्हि प्रतिपाद्यमेव प्रतिपादनीयम् इति कश्चन नियमः स्वीकृतः अस्ति, अन्यथा प्रेक्षावतां तत्र प्रवृत्तिर्न स्यात्। यत्किमपि प्रतिपाद्यते चेत् प्रेक्षावतां प्रवृत्तिर्न स्यात्। तर्हि यत् प्रतिपादितं तद् अवश्यं सङ्गतं स्यात् इति व्याप्तिरस्ति। यद्यत् प्रतिपाद्यते तत्सर्वं सङ्गतमेव प्रतिपादितं, यद्यत् सङ्गतं तत्सर्वं प्रतिपादनीयमिति नास्ति, परन्तु यत् प्रतिपादितं तत्सर्वं सङ्गतं स्यात् इति नियमः कर्तव्यः। तर्हि शास्त्रान्तर्भावः इदानीं क्रियमाणस्य अस्य विचारस्य अस्मिन् ब्रह्मविचारात्मके शास्त्रे अन्तर्भावः अस्ति इति प्रदर्शनीयं। कृत्स्नं शास्त्रं, किं शास्त्रमिदं? ब्रह्मविचारशास्त्रं। तर्हि ब्रह्मविचारशास्त्रे अस्य अन्तर्भावः युज्यते वा? युज्यते इति एतत् प्रदर्शनं शास्त्रसङ्गतिः इति उच्यते। ब्रह्मविचारशास्त्रेण सम्बद्ध एव अयं विषयो निरूप्यते इत्येतत् प्रदर्शनं क्रियते किल, तत् प्रदर्शनेन किं भवति? ब्रह्मविचारशास्त्रसङ्गतत्वम् अस्य लभ्यते, तत् शास्त्रसङ्गतिः इत्यनेन निरूप्यते। अनन्तरम् अध्यायसङ्गतिः। अध्यायसङ्गतिर्नाम अत्र चत्वारः अध्यायाः वर्तन्ते। अयं समन्वयाध्यायः। समन्वयाध्याये अस्य निवेशः किमर्थं? शास्त्रे यत्र कुत्रापि निवेशो भवतु इत्युक्ते तथा न। समन्वयाध्याये अस्य एतस्मात् कारणात् अत्र समन्वयाध्याये अस्य निवेशः युज्यते इत्येतत् प्रदर्शनेन समन्वयाध्यायान्तर्गतत्वं सङ्गतं भवति इति निरूप्यते। अयम् अध्यायसङ्गतिः। एवं पादसङ्गतिरपि, तत्र प्रतिपादम् एकैकः अंशः कश्चन अनुगमः कृतः अस्ति, तस्मिन् पादे निरूपितानां विषयाणां कश्चन अनुगमः अस्ति। स्पष्टब्रह्मलिङ्गकानां वाक्यानां ब्रह्मणि समन्वयः प्रथमे पादे एवमस्ति। अस्पष्टब्रह्मलिङ्गकानां द्वितीये पादे, एवं रीत्या तत् किम् इति इदानीं न वदामि, तत् किञ्चित् अधिकरणानां परिचयं प्राप्य अनन्तरं वक्तव्यम्। आदौ एव तद् वक्तुं शक्यते, परन्तु श्रोतुं बोद्धुं क्लेशो भवति। स्पष्टब्रह्मलिङ्गकत्वं नाम किम् इत्यस्य परिष्कारः अस्ति, आपाततः न स्वीकर्तव्यं। स्पष्टं ब्रह्मलिङ्गं यस्य विषयवाक्यस्य ब्रह्मलिङ्गं स्पष्टं, यस्मिन् विषयवाक्ये ब्रह्मलिङ्गं स्पष्टमस्ति तत् विषयवाक्यं स्पष्टब्रह्मलिङ्गकम् इति तस्य वाच्यार्थः लभ्यते। एवं स्पष्टब्रह्मलिङ्गकानां वाक्यानां विचारः प्रथमे पादे प्रवर्तते इति अस्ति सामान्यतः। तस्य परिष्कारः अपेक्षते। किमर्थं नाम, अन्यथा यदि विषयवाक्ये ब्रह्मलिङ्गम् अत्यन्तं स्पष्टमस्ति तर्हि विचारः एव किमर्थं? स्पष्टं खलु, ब्रह्म इव प्रतिपाद्यते इति स्यात्। अतः तत्र परिष्कारः अपेक्षते। तदस्तु, इदानीम् एवं रीत्या सङ्गतयः वर्तन्ते। एवञ्च एतत् सर्वं त्रयम्, इदानीं मया सङ्गतित्रयम् उक्तं। शास्त्रान्तर्भावः, पादान्तर्भावः, अध्यायान्तर्भावः, पादान्तर्भावश्चेति। एवं त्रेधा अन्तर्भावसङ्गतयः। एतत् सर्वं तत्र विद्वांसः यदा अधिकरणे वाक्यार्थं कुर्वन्ति तदा अत्र शास्त्रान्तर्भावः, अध्यायान्तर्भावः एवं वदन्ति, उक्त्वा एव वाक्यार्थं कुर्वन्ति। अनन्तरम् अन्यत् सर्वम् आनन्तर्यसङ्गतिः। आनन्तर्यसङ्गतिः सङ्गतयः कति वर्तन्ते इत्यत्र गणना नास्ति, अनन्ताः भवितुमर्हन्ति। तत्र आनन्तर्यं नोच्यते, अन्तर्भावः उच्यते। अस्मिन् शास्त्रे इदम् अन्तर्भूतम् इति कथम् उच्यते भवता इति खलु प्रतिपाद्यते। अत्र तथा न। जन्माद्यधिकरणं तत्र
जिज्ञासाधिकरणानन्तरं कुतः प्रवृत्तम् इत्यस्यां जिज्ञासायां कः सम्बन्धः तेन इति एकः सम्बन्धः निरूप्यते। तत्र व्याख्यानेषु पश्यामश्चेत् एकस्मिन् व्याख्याने एका सङ्गतिः दृष्टा भवति, अन्यत्र अन्या सङ्गतिः, एतत् सर्वं सम्भवति। यतः तत्र भिन्नभिन्नरीत्या अनेकविधाः सङ्गतयः एकत्रैव निरूपयितुं शक्यन्ते इत्यस्ति। तत्र अनेकाः सङ्गतयः प्रसिद्धाः, उपजीव्योपजीव्यभावः, कार्यकारणभावः, आपवादिकीसङ्गतिः, दृष्टान्तसङ्गतिः, उत्थाप्योत्थापकभावः, दृष्टान्तसङ्गतिः, उत्थापकभावः इत्यपि उच्यते अत्र कैश्चित्। प्रतिज्ञायां कृतायां किं लक्षणम् इति उत्थापनं भवति, उत्थाप्यते। उपोद्घातसङ्गतिः, आक्षेपसङ्गतिः, बहुविधाः सङ्गतयः तत्र तत्र उच्यन्ते। ईक्षत्यधिकरणे एवं सत्यं। तर्हि सङ्गतिर्नास्ति इति, आनन्तर्यसङ्गतिर्नास्ति इति आक्षेपः। एवं पादान्तर्भावः न युज्यते इति सत्यम्। एतादृशान् आक्षेपान् अपि कुर्वन्ति अस्मिन् विषये। इदानीं प्रविशामः, साक्षात् ग्रन्थं प्रविशामः। जन्माद्यस्य यतः जन्म उत्पत्तिः आदिः अस्य इति तद्गुणसंविज्ञानो बहुव्रीहिः। जन्म प्रथमतः विग्रहः उच्यते। अत्र जन्म आदि, अत्र पदच्छेदः कथं? जन्माद्यस्य यतः इत्यस्ति, यतः इति पदं स्पष्टमस्ति। अस्य इति पदं जन्म आदि एवं पदच्छेदः वा न, जन्मादि इति एकं पदं, जन्मादि एकं पदम्, अस्य इति एकं पदं, यतः इति पदत्रयं। तत्र जन्मादि इति पदं बहुव्रीहिसमासः। जन्मादि, जन्म आदि, आदि यस्य सः जन्मादि, यस्य तत् जन्मादि। अत्र भाष्यकारैः जन्मादिः इति पुल्लिङ्गपदं नोक्तं। तथा यदि स्यात् तर्हि जन्मादिरस्य यतः इति स्यात्। जन्मादिरस्य इति नोक्तं, किन्तु जन्माद्यस्य, तर्हि जन्मादि इति नपुंसकलिङ्गपदं। तेन किं ज्ञायते इत्युक्ते अन्यपदार्थः नपुंसकलिङ्गम् इति ज्ञायते। अन्यपदार्थवाचकं पदं नपुंसकं भवेत् इति ज्ञायते। तर्हि जन्मस्थितिभङ्गम् अन्यपदार्थः। जन्म आदि अस्य तत् जन्मादि, जन्म आदि अस्य तत् जन्मादि। तत् किं? जन्मस्थितिभङ्गं। जन्म च स्थितिश्च भङ्गश्च एतेषां समाहारः जन्मस्थितिभङ्गं नपुंसके आयाति। अन्यथा तदिति न शक्यते खलु। समाहारद्वन्द्वश्चेत् नपुंसके निर्देशः सम्भवति, नपुंसके एव निर्देशः। तस्मात् जन्मस्थितिभङ्गं, जन्मस्थितिभङ्गसमुदायस्य जन्म खलु आदि, आदौ वर्तते। अस्मिन् समुदाये जन्मनः आदित्वं वर्तते। अतः जन्म आदि, कस्य आदिः? जन्मस्थितिभङ्गस्य आदि, जन्मस्थितिभङ्गसमुदायस्य आदि। भङ्गो नाम लयः, भङ्गो नाम लयः। एवञ्च जन्मादिशब्दस्य जन्म, उत्पत्तिः, आदि, आदिः, अस्य आदिशब्दः नित्यपुल्लिङ्गः। आदिशब्दः स्वतः पुल्लिङ्गशब्दः, आदिः इत्येव। जन्म, जन्मशब्दस्य अर्थः उत्पत्तिः, आदिः, अस्य कस्य? जन्मस्थितिभङ्गस्य, जन्मस्थितिभङ्गसमुदायस्य। सः आदि, तत् इत्युक्ते जन्मस्थितिभङ्गं, जन्मस्थितिभङ्गं समासार्थः। जन्मस्थितिभङ्गं समासार्थः। समासार्थो नाम बहुव्रीह्यर्थः। बहुव्रीहिस्तु अन्यपदार्थप्रधानः। तर्हि अन्यपदार्थ एव खलु बहुव्रीह्यर्थः। अयं तु बहुव्रीहिसमासः। बहुव्रीहिसमासस्य अन्यपदार्थ एव अर्थः। अन्यपदार्थः कः? जन्मस्थितिभङ्गं। तस्मात् किं लिखति? जन्मस्थितिभङ्गं समासार्थः
इति लिखति। अन्यश्च विशेषः लिखितः तद्गुणसंविज्ञानो बहुव्रीहिः। अयं तद्गुणसंविज्ञानो बहुव्रीहिः। तत् किम्? एवं समासघटकपदार्थस्यापि क्रियान्वयो यत्र वर्तते तत्र तद्गुणसंविज्ञानो बहुव्रीहिः। सर्वादीनि सर्वनामानि इत्यत्र भाष्ये व्याकरणभाष्ये अयं विचारः आगतः। सर्वशब्दस्यापि सर्वनामसंज्ञा अपेक्षते। एवञ्च सर्वादीनि इत्यत्र आदिपदमस्ति। सर्वादीनि इत्यनेन आदिपदेन सर्वपदरहितः समुदायः यदि अन्यपदार्थत्वेन गृह्यते तर्हि सर्वपदस्य सर्वनामसंज्ञा न स्यात्। अतः अत्र तद्गुणसंविज्ञानबहुव्रीहिः इत्युक्तम्। अस्माकं भाषायां विशेषणं कार्यान्वयी इत्युच्यते खलु। विशेषणं वा उपलक्षणं वा उपाधिर्वा इत्युच्यते खलु। तद्वत् विशेषणं चेत् तद्गुणसंविज्ञानबहुव्रीहिः, उपलक्षणं वा उपाधिर्वा भवति तर्हि अतद्गुणसंविज्ञानबहुव्रीहिः इति वक्तुं शक्यते। तद्गुणसंविज्ञानबहुव्रीहिः अतद्गुणसंविज्ञानबहुव्रीहिः। अत्र लम्बकर्णमानय चित्रगुमानय इति उदाहरणद्वयं भाष्यकारैः प्रदर्शितं महाभाष्ये। लम्बकर्णमानय इत्यत्र लम्बकर्णः इति पदं लम्बकर्णं देवदत्तम् आनय। लम्बकर्णः कश्चन देवदत्तः लम्बौ कर्णौ यस्य सः लम्बकर्णः तम् आनय इत्युक्ते कर्णयोरपि आनयनं भवति किल। कर्णं वर्जयित्वा आनयनं न भवति। अयं तद्गुणसंविज्ञानबहुव्रीहिः। चित्रगुमानय चित्राः गावः यस्य सः कश्चित् देवदत्तः वर्तते तस्य चित्राः विचित्राः गावः वर्तन्ते तम् आनय इत्युक्ते गोभिः सह आगच्छति इति नास्ति। सः एकाकी आगन्तुं शक्नोति। एवं न भवति। अतः एवं विवक्षा एव न भवति तत्र। तस्मात् सः अतद्गुणसंविज्ञानो बहुव्रीहिः। शब्दस्य कः अर्थः इत्युक्ते तस्य गुणस्य संविज्ञानं यस्मिन् बहुव्रीहौ सः तद्गुणसंविज्ञानः। सोऽपि एकः बहुव्रीहिसमासः तद्गुणसंविज्ञानः। तस्य इत्यनेन अन्यपदार्थस्य ग्रहणं कर्तव्यं। तस्य अन्यपदार्थस्य गुणः इत्यनेन तदन्वयी पदार्थः इत्युक्ते तत्सम्बन्धी यः पदार्थः समासघटकः तस्य गुणस्य समासघटकस्य पदार्थस्य संविज्ञानं क्रियान्वयितया बोधः यस्मात् बहुव्रीहिसमासात् भवति सः तद्गुणसंविज्ञानो बहुव्रीहिः। इदानीं लम्बत्वविशिष्टकर्णौ गुणशब्देन तस्य देवदत्तस्य लम्बकर्णौ गुणः नाम तस्य विशेषः इत्यर्थः। तस्य गुणस्य संविज्ञानं तत्सम्बन्धिक्रियान्वयितया विज्ञानं यस्मात् समासात् भवति सः समासः तद्गुणसंविज्ञानः बहुव्रीहिः इति। स्पष्टं खलु? पर्याप्तम्। एवञ्च पर्याप्तं न, अत्र योजनीयं जन्मस्थितिभङ्गं समासार्थः इत्यत्र जन्मस्थितिः भङ्गः। अत्र कथं जन्मादि इत्यस्ति। का क्रिया? का अत्र क्रिया? कारणत्वं क्रिया वा? न तथा न अत्र अस्ति इति अध्याहर्तव्यं। सा अत्र क्रियाशब्देन गृह्यते। जन्म आदि अस्य अस्ति इति जन्म अस्ति इति अस्माभिः नोच्यते तावदेव खलु। जन्म आदि अस्य अस्ति इति जन्मादि। तर्हि किं भवति? कस्मिन् सूत्रे? किमर्थं योजनीयं तत्र?
अस्ति इति क्रिया अस्ति, अस्ति इति क्रियायाम् अन्यपदार्थः अन्वेति। अन्यपदार्थः कः? जन्मस्थितिभङ्गं। सः अन्यपदार्थः अस्ति क्रियया सह अन्वेति वा? अस्ति क्रिया इति न जन्मन क्षम्यतां अस्ति क्रिया जन्म अस्ति क्रियायां जन्मनोऽपि अन्वयः अस्ति किल? स्थितिभङ्गयोरेव अन्वयः इति न। जन्म आदि अस्य इदानीं सर्व आदीनि सर्वनामानि इत्यत्र सर्वशब्दस्यापि सङ्ग्रहः क्रियते किल? सर्वशब्दस्यापि सङ्ग्रहः क्रियते किल? सर्वविश्व उभय इति अन्येषां शब्दानां न, अन्यैः शब्दैः सह प्राथमिकस्य सर्वशब्दस्यापि सर्वनामत्वेन सङ्ग्रहः क्रियते किल? सर्व आदीनि सर्वनामानि भवन्ति इति वक्तव्यं। सर्व आदि येषां तानि भवन्ति, तानि सर्वनामानि भवन्ति इति खलु योजनं कर्तव्यम्। एवमेव अत्रापि जन्म आदि यस्य स्थितिभङ्गस्य जन्मस्थितिभङ्गस्य तत् जन्मस्थितिभङ्गम् इत्युक्ते जन्मनोपि ग्रहणम् अस्ति वा न वा? समासघटकस्य जन्मनः अपि ग्रहणम् अस्ति इति दर्शनाय तद्गुणसंविज्ञानो बहुव्रीहिः इत्युक्तं। यदि एवं न स्यात् क्रिया इत्यनेन अस्ति इति क्रिया ग्राह्या। जन्म अस्ति प्रत्येकं सम्बन्धो भवति। जन्म अस्ति, स्थितिः अस्ति। पश्यतु भोः, अन्यपदार्थः यदा गृह्यते, अन्यपदार्थः यदा क्रियायाम् अन्वेति तदा समासघटकस्य पदार्थः सर्वस्यापि पदार्थस्य अन्वयो भवति इति विवक्षा अस्ति। अन्यपदार्थः देवदत्तः यदा आनीयते तदा समासघटकस्य लम्बकर्णयोरपि आनयनं भवति। समासघटकयोः लम्बकर्णयोरपि आनयनं भवति। एवमेव अत्रापि जन्मस्थितिभङ्गस्य अन्यपदार्थस्य ब्रह्म नोच्यते, जन्मस्थितिभङ्गम् एव अन्यपदार्थः। जन्मस्थितिभङ्गम् इत्युक्ते जन्मस्थितिश्च भङ्गश्च एतेषां समाहारः इत्येव। ब्रह्म न, किं भोः, ब्रह्म न, जन्मस्थितिभङ्गं तावदेव। सः बहुव्रीहिर्न। जन्मस्थितिभङ्गम् इत्युक्ते जन्मस्थितिभङ्गं तावदेव, बहुव्रीहिर्न, समाहारद्वन्द्वः सः। जन्मस्थितिभङ्गम् अन्यपदार्थः। जन्म अस्य जन्म आदि अस्य कस्य? जन्मस्थितिभङ्गस्य। तत् जन्मस्थितिभङ्गम् अस्ति इति एका क्रिया अध्याह्रियते खलु। अस्याम् अस्ति क्रियायाम्, अध्याहृतायाम् अस्ति क्रियायाम् अन्यपदार्थस्य जन्मस्थितिभङ्गस्य यदा अन्वयो भवति तदानीं जन्मनोऽपि अन्वयः अवश्यम् इष्यते इति सूचनाय। नो चेत् कदाचित् जन्म आदि यद्ययम् अतद्गुणसंविज्ञानबहुव्रीहिः स्यात् तर्हि अन्यपदार्थः तत्र युष्माकं किमर्थं मया विवरणं क्रियते, जन्मस्थितिभङ्गम् अस्ति इत्युक्ते जन्मनः अन्वयो न भवति वा? अवश्यं भवत्येव किल, भवत्येव किल, भवति वा न वा इति किमर्थं शङ्का इत्युक्ते तथा न। यदि अयम् अतद्गुणसंविज्ञानबहुव्रीहिः स्यात् तर्हि जन्म आदि अस्य इत्यनेन स्थितिभङ्गयोरेव ग्रहणं कर्तव्यं। जन्म आदि अस्य स्थितिभङ्गस्य इति विवक्षानुसारेण तथा ग्रहणं कर्तव्यम् अभविष्यत्। तथा च स्थितिभङ्ग एव अन्यपदार्थः। तर्हि स्थितिभङ्गकारणत्वमेव ब्रह्मणो लक्षणमिति स्यात्। जन्मकारणत्वं ब्रह्मणो लक्षणं नोक्तं स्यात्। स्थितिभङ्गयोः कारणं ब्रह्म इत्येव स्यात्। न भवति। यदि द्वयोरेव ग्रहणम् अतद्गुणसंविज्ञानबहुव्रीहिश्चेत् तथा अभविष्यत्, अतएव तथा न वक्तव्यमिति उच्यते भाष्यकारे। अन्या का क्रिया अत्र? न न न, जन्मस्थितिभङ्गं तथा न। समासस्य वर्णनकाले काचन क्रिया अध्याह्रियते इति।
तां क्रियां स्वीकृत्य वक्तुं शक्यते समासस्य वर्णनकाले अन्या क्रिया अध्यार्तव्या अन्या क्रिया किमर्थं स्वीकर्तव्या इदमेव भवतु तेन किमुच्यते सम्यगेव तत्र लम्बकर्णम् आनय इत्युच्यते खलु तद्वत् किञ्चित् योजयितुं शक्यते योजनेपि सम्भवति तत्र दोषो नास्ति परन्तु अन्य आनया नया इत्यादि अध्यार्तुं न शक्यते जन्मादि लम्बकर्णः लम्बौ कर्णौ यस्य सः लम्बकर्णः जन्मादि जन्मादि किम् अध्यार्तव्यं का क्रिया जन्मादि नश्यति वा पश्याम यदि काचन योग्या क्रिया अध्यार्तुं शक्यते तर्हि भवतु नापेक्षते इति नापेक्षते द्रष्टव्यं दृष्ट्वा वदामि तथा रीतिः न दृश्यते एवमेव निरूपणं क्रियमाणं दृश्यते अन्यां क्रियाम् आदाय अस्ति इत्यत्र योजनं कृत्वा उच्यते चेत् वा कुत्र तदेव उचितम् उक्तं मया अन्यस्याः अन्यायाः क्रियायाः इति वदति अन्यायः अन्याय्यं जन्म उत्पत्तिरादिरस्य इति तद्गुणसंविज्ञानो बहुव्रीहि जन्मस्थितिभङ्गं समासार्थः जन्मनश्च आदित्वं श्रुतिनिर्देशापेक्षं वस्तुवृत्तापेक्षं च जन्मनश्च आदित्वं जन्मस्थितिभङ्गेषु जन्मस्थितिः जन्म च स्थितिश्च भङ्गश्च समाहारं कृत्वा उक्तं भाष्यकारैः तत्र जन्मैव आदिः इति कथं ज्ञायते जन्मैव आदिः कारणम् इत्यर्थे अत्र प्रयोगो नास्ति अत्र अत्र प्रथमावयवः इत्यर्थः आदिशब्दः कारणमित्यर्थे प्रयुज्यते अत्र तथा न अत्र तु प्रथमावयवः जन्मस्थितिभङ्ग तत्र प्रथमावयवः इत्यर्थः अत्र समुदाये अयं प्रथमावयवो भवति इति तत्र कुतः प्रथमावयवः अयं प्रथमतः एव जन्म भवति इत्यत्र किं कारणं किं प्रमाणम् इत्युक्ते जन्मनश्च आदित्वं श्रुतिनिर्देशापेक्षं वस्तुवृत्तापेक्षं च श्रुतौ निर्देशः तथैव अस्ति श्रुतिनिर्देशस्तावत् यतो वा इमानि भूतानि जायन्ते इति इत्यस्मिन् वाक्ये जन्म तदेव उक्तं वस्तुवृत्तापेक्षं च इति अग्रे उच्यते प्रथमतः श्रुतिनिर्देशः उच्यते यतो वा इमानि भूतानि जायन्ते इत्यस्मिन् वाक्ये जन्मस्थितिप्रलयानां क्रमदर्शनात् अयमेव क्रमः वस्तुवृत्तमपि वस्तुवृत्तं नाम वस्तुस्थितिः इत्यर्थः वस्तुस्थितिरपि इयमेव खलु कुतः जन्मना लब्धसत्ताकस्य धर्मिणः स्थितिप्रलयसम्भवात् जन्मना लब्धसत्ताकं वस्तु तस्यैव खलु स्थितिः प्रलयश्च सम्भवति जन्मैव न भवति चेत् स्थितिर्भवति वा प्रलयो भवति वा न भवति अतः वस्तुवृत्तापेक्षं च अनन्तरम् अस्य जन्मादि जन्म आदि अस्य तन्न जन्मादि अस्य इति सूत्रे अस्य इति वर्तते तस्य वर्णनं क्रियते जन्मादि इत्यस्य बहुव्रीहि समासत्वात् तत्र एकः सर्वनामशब्दः आगच्छति जन्म आदि यस्य तत्र यस्य इत्यस्य जन्मस्थितिभङ्गस्य इत्यर्थः इदानीं सूत्रे अस्य इत्यस्ति जन्मादि अस्य बहुव्रीहि समासः
अस्य इति सूत्रघटकस्य अस्य पदस्य अस्य इति पदस्य व्याख्यानं क्रियते। अस्येति प्रत्यक्षादिसन्निधापितस्य धर्मिणः इदमा निर्देशः। इदं शब्दस्य अस्य इति रूपम्। इदं शब्दस्तु प्रत्यक्षदृष्टे प्रयुज्यते किल। इदम् इति प्रत्यक्ष अधिकं न वक्तव्यं। वैयाकरणसिद्धान्तकौमुदीयम् इति पर्यन्तं किमर्थम् इदम् इति प्रत्यक्षनिर्दिष्टम् उच्यते इति वक्तुं तत्र बहुत्र वर्तते तत्। इदमिति प्रत्यक्षदृष्टस्य खलु इदमा निर्देशः भवति, परन्तु अत्र तथा न विवक्षा। केवलं प्रत्यक्षदृष्टस्यैव कारणं ब्रह्म इत्यस्ति वा? अतः प्रत्यक्षादिसन्निधापितस्य इदमा निर्देशः इति भाष्यकारे लिखितं। प्रत्यक्षेण वा अनुमानेन वा यत्किञ्चित् सिद्धं प्रपञ्चे तस्य सर्वस्यापि इदं कारणं ब्रह्म कारणमेव इति विवक्षा वर्तते। तर्हि यत्किञ्चित् जायमानमस्ति जगन्मात्रस्य जायमानस्य सर्वस्यापि ग्रहणं, जायमानस्य सर्वस्यापि ग्रहणं, समग्रस्य प्रपञ्चस्य न। अत्र कुत्रचित् म्यूट् कर्तव्यं कैश्चित्। भवति भवति नास्ति न जन्म वर्तते चेदेव नाशः इति नोक्तं। जन्म भवति चेदेव नाशः इति अत्र नोक्तं। तथा वा? सत्यं। जन्मना लब्धसत्ताकस्यैव स्थितिप्रलयौ सम्भवतः इति उक्तम्। एवम् एवं जन्मनः अभावेपि स्थितिप्रलयौ सम्भवति किल इति सत्यं। समीचीनं। तदेव तत्र सामान्यतः उत्सर्गतः उक्तमित्येव स्वीकर्तव्यम्। उत्सर्गतः उक्तमित्येव। अथवा एवं किं कर्तव्यं, योगक्षेमसाधारणकारणत्वम् अविद्यां प्रत्यपि उत्पत्तिकारणत्वं ब्रह्मणो नास्ति चेदपि योगक्षेमसाधारणकारणता अस्ति एव। योगक्षेमसाधारणकारणता इति उच्यते खलु, ब्रह्म विना अविद्यायाः स्थितिर् न भवति इति। एवं तदपि योजयित्वा उक्तमिति मन्तव्यम्। प्रश्नः समीचीनः। यतः जन्मना लब्धसत्ताकस्यैव स्थितिभङ्गौ भवतः इत्युक्ते तथा नास्ति। अविद्यायाः जन्म विनापि स्थितिः भङ्गश्च उच्यते। अतः योगक्षेमसाधारणकारणतां स्वीकृत्य निर्वाहं कुर्मः। अन्यत् किमपि समाधानं व्याख्याने किमपि अस्ति वा इति पश्यामि। अन्येषु व्याख्यानेषु अस्मिन् विषये किमपि लिखितं वा इति पश्यामि। अस्येति प्रत्यक्षादिसन्निधापितस्य इदमा निर्देशः। एवञ्च प्रत्यक्षादिप्रमाणेन येन केनापि प्रमाणेन यत्किञ्चित् सिद्धम् उत्पद्यमानं तस्य सर्वस्य कारणम्। अविद्यां प्रति कारणत्वव्यवहारः क्वचिदेवं रीत्या कृतश्च दृश्यते। नाम कारणत्वमादाय अविद्यां प्रति कारणम् इति कश्चित् व्यवहारः कुत्रचित् योजनीयः भवति। न अत्र किमस्ति, मया उत्सर्गतः इत्युक्तं खलु, तदपि पर्याप्तं। किं भवति, जन्मनश्च आदित्वं युज्यते। भूयसां पदार्थानां तत्र जन्मना उत्सर्गः अयं भवति खलु, तावन्मात्रेण अत्र तावदेव अपेक्षते। यतः अत्र जन्म इति किमर्थं प्रथमतः निर्दिष्टम् इत्यस्य किञ्चित् उत्तरं वक्तव्यं। तत्र कश्चित् पदार्थः जन्म विनापि भङ्गं प्राप्नोति चेदपि तत्र अत्यन्तं कतिपय अङ्गुलीगणनीयाः पदार्थाः तथा भवन्ति। भूयसां पदार्थानां जन्म स्थितिः प्रलयः अयमेव क्रमः दृश्यते।
इति उत्सर्गतः उत्सर्गमादाय उक्तम् इत्यपि पर्याप्तं भवति। अंडे विद्यमानस्य जन्मनः प्रागेव सत्ताकस्य जन्मना इति जन्म विनापि लब्धसत्ताकं किञ्चित् अस्ति किल अविद्या। यद्यद् लब्धसत्ताकं यद्यद् लब्धसत्ताकं तत्तत् जन्मवत् इति नास्ति व्याप्तिः इति। आग्रहस्तु तत्रैव तद्भवति। पश्यामः व्याख्याने किमपि अस्ति वा इति पश्यामः। षष्ठी जन्मादिसम्बन्धार्था अस्य इति इदं शब्दस्य अर्थः उक्तः। इदं शब्दोत्तरं षष्ठी वर्तते, सम्बन्धसामान्ये षष्ठी सा। तर्हि जन्मादिसम्बन्धार्था जन्मादिसम्बन्धि अस्य सन्निधापितं प्रापितं ज्ञापितम् इत्यर्थः। प्रत्यक्षादिप्रमाणेन ज्ञापितस्य उपस्थापितस्य समग्रस्य प्रपञ्चस्य जन्म स्थितिः भङ्गश्च यस्मात् भवति तद् ब्रह्म इति सूत्रार्थः पर्यवस्यति। सम्बन्धसामान्ये षष्ठी। एवञ्च इदं पदार्थः यः वर्तते, इदं पदस्य यो अर्थः जगत् तत्सम्बन्धिजन्मस्थितिलयः यस्मात् भवति इति सूत्रार्थो लभ्यते। यतः इति कारणनिर्देशः, यतः इति कारणं निर्दिश्यते। यस्मात् भवति तत्, यस्मात् भवति तत् अस्य जगतः नामरूपाभ्यां व्याकृतस्य अनेककर्तृभोक्तृसंयुक्तस्य प्रतिनियतदेशकालनिमित्तक्रियाफलाश्रयस्य जन्मस्थितिभङ्गं यतः सर्वज्ञात् सर्वशक्तेः मनसाप्यचिन्त्यरचनारूपस्य जन्मस्थितिभङ्गं यतः सर्वज्ञात् सर्वशक्तेः कारणात् भवति तद्ब्रह्म इति वाक्यशेषः अन्ततो गत्वा एवं सूत्रार्थः पर्यवस्यति। तत्र भाष्यकारैः कानिचित् विशेषणानि, जगतः विशेषणानि, जगत्कारणस्य च विशेषणं दत्तं। तत्र विशेषणस्य कृत्यं वक्तव्यं। नामरूपाभ्यां व्याकृतत्वम् एकं विशेषणम्, अनेककर्तृभोक्तृसंयुक्तत्वं, प्रतिनियतदेशकालनिमित्तक्रियाफलाश्रयत्वं, मनसाप्यचिन्त्यरचनारूपत्वम् एतत् जगतो विशेषणम्। एतादृशस्य जगतः जन्मस्थितिभङ्गं यतः यस्मात् सर्वज्ञात् सर्वशक्तेः सकाशात् परमात्मनः सकाशात् भवति तत् ब्रह्म परमात्मा, सः परमात्मा इति वाक्यशेषः इति आयातम्। अत्र दलकृत्यं नाम प्रति विशेषणम् एवं कृत्यं वक्तुं न शक्यते, परन्तु सामान्यतः अस्य किञ्चित् कृत्यं निरूपणीयं। भामत्यादौ निरूपितम् इत्युक्ते अचेतनप्रधानादीनां व्यावृत्त्यर्थमेव भाष्यकारैः एतादृशं विशेषणं जगतः दत्तम् इति। अत्र अचेतनप्रधानादीनां व्यावृत्तिः कर्तव्या, शून्यवादस्य व्यावृत्तिः कर्तव्या, शून्यं जगत्कारणम् इति पक्षस्य व्यावृत्तिः कर्तव्या, परमाणुपक्षस्य व्यावृत्तिः कर्तव्या, जीवानामेव अनेकेषां जगत्कारणत्वम् इति पक्षस्य व्यावृत्तिः कर्तव्या, जीवानां मध्ये एव कस्यचित् योगाद्यनुष्ठानलब्ध सामर्थ्यस्य महापुरुषस्य जगत्कारणत्वम् इति पक्षः व्यावर्तनीयः, स्वभाववादस्य व्यावृत्तिः कर्तव्या। इत्युक्ते स्वभाववादो नाम कारणमेव नापेक्षते इति वादः, तस्य व्यावृत्तिः कर्तव्या। कालादीनां केषाञ्चित् एवञ्च व्यावर्त्याः अनेके वर्तन्ते। जगत्कारणत्वं येषां प्रसक्तं तत्तन्मतानुसारेण तस्य सर्वस्यापि व्यावृत्त्यर्थम् एतादृशविशेषणानि भाष्यकारैः जगतः विशेषणानि दत्तानि इति भामत्यां निरूपणमस्ति। तत् सारांशं श्वः वदामि, विस्तरेण न वदामि, तत् भामती पठनकाले पश्यामः। सारतः वदामि, श्वः वदामि, अद्य तावदेव समापयामः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वरि।